श्रीमद् वाल्मीकि रामायणं किष्किन्धाकाण्डम् अष्टात्रिंशः सर्गः। शिबिकाम् अधिरुह्य सौमित्रिणा सहागत्य पादयोः प्रणमन्तं सुग्रीवं परिष्वज्योपवेश्य रामः संग्रहेण राजतन्त्रं समुपदिशन् कार्यं स्मारयति। रामप्रसादं प्रशंसन् सुग्रीवः स्वोद्यमं निवेद्य संख्येय कपिबलप्रापणं ख्यापयन् परितोषयति। प्रतिगृह्य च तत्सर्वम् उपायनमुपाहृतं वानरान् सान्त्वयित्वा च सर्वानेव व्यसर्जय विसर्जयित्वा स हरीन् सहस्रान् कृतकर्मणः मेने कृतार्थमात्मानं राघवं च महाबलं स लक्ष्मणो भीमबलं सर्ववानरसत्तमम् अब्रवेत् प्रश्रितं वाक्यं सुग्रीवं संप्रहर्षितम् संप्रहर्षयन् अब्रवीत् प्रश्रितं वाक्यं सुग्रीवं संप्रहर्षयन् किष्किन्धाय विनिष्क्रामं क्रामय यदि ते सौम्य रोचते। तस्य तद्वचनं श्रुत्वा लक्ष्मणस्य सुभाषितम् सुग्रीवः परमप्रीतो वाक्यमेतत्तु वाचः एवं भवतु गच्छाम स्थेयं त्वच्छासने मया। तमेव मुक्त्वा सुग्रीवो लक्ष्मणं शुभलक्षणं विसर्जयामास तदा ताराद्याश्चैव योषितः। एहित्युच्चैर्हरिवरान् सुग्रीवस्समुदाहरत्। तस्य तद्वचनं श्रुत्वा हरय शीघ्रमाययुः बद्धाञ्जलिपुटा सर्वे ये स्युश्रीदर्शनक्षमाः। तानुवाच तत प्राप्तन् राजार्कसदृशप्रभः उपस्थापयत क्षिप्रं शिबिका मम वानराः। श्रुत्वा तु वचनं तस्य हरय शीघ्रविक्रमाः। समुपस्थापयामासुः शिबिकां प्रियदर्शनां तामुपशापितां दृष्ट्वा शिबिकां वानराधिपः। लक्ष्मणारुह्यतां शीघ्रम् इति सोऽभित् त्रिमब्रवीत् इत्युक्त्वा काञ्चनं यानं सुग्रीवसूर्यसन्निभं बहुर्भिर्हरिभिर्युक्ता मारुरोह स लक्ष्मणः। पाण्डुरेण तपत्रेण ध्रियमाणेन मूर्धनि शुक्लैश्च वा बालव्यजनैर् दूयमानैः समन्ततः शङ्खभेरीनिनादेश्च बन्दिभिश्चाभिनन्दितः। निर्ययौ प्राप्य सुग्रीवो राजाश्रियम् अनुत्तमां स वानरशतैस्तीक्ष्णैर् बहुभिः शस्त्रपाणिभिः परिकीर्णो ययो यत्र रामो व्यवस्थितः। सतं देशमनुप्राप्य श्रेष्ठं रामनिषेवितम् अवातरन्महातेजाः शिबिकायाः स लक्ष्मणः। आसाद्य च ततो रामं कृताञ्जलिपुटोऽभवत्। कृताञ्जलौ स्थिते तस्मिन् वानराश्चाभवंस्तथा। तटाकमिव तं दृष्ट्वा रामकुङ्मलपङ्कजं वानराणां महत्सैन्यं सुग्रीवे प्रीतिमानभूत्। पादयोः पतितं मूर्ध्ना तमुत्ताप्य हरीश्वरं प्रेम्णा च बहुमाना च राघवः परिष्वज्य च धर्मात्मा निषिदोति ततो ब्रवीत्। निषन्नं तं ततो दृष्ट्वा क्षितौ रामो ब्रवीत् ततः धर्ममर्थं च कामं च काले यस्तु निषेवते। विभज्य सततं वीर स राजा हरिसत्तम हित्वा धर्मं तथार्थं च कामं यस्तु निषेवते।
न वृक्षाग्रे यथा सुप्तः पतित प्रतिबुध्यते अभित्राणां वदे युक्तो मित्राणां संग्रहे रतः त्रिवर्ग फलमुक्ता च राजा धर्मेण युज्यते उद्योग समयत्वेष प्राप्त शत्रुनिषूदन संचिन्त्यतां हि पिङ्गेश हरिभिः सह मन्त्रिभिः एवमुक्तस्तु सुग्रीवो रामं वचनमब्रवीत् प्रनष्टाश्चिष्ट कीर्तिश्च कपिराज्यं च शाश्वतं त्वत्प्रसादान् महाबाहो पुनः प्राप्तमिदं मया तव देव प्रसादाच्च भ्रातुश्च जयताम्बर कृतं न प्रतिकृत कुर्याद्य पुरुषाणां हि दूषकः एते वानरमुख्याश्च शतशत्रुसूदन प्राप्ताश्चादाय बलिनः पृथिव्यां सर्ववानरान् वृक्षाश्च वानरा शूरा गोलाङ्गुला गोलाङ्गुलाश्च राघव कान्त कान्तारवनदुर्गाणाम् अभिज्ञा घोरदर्शनाः देवगन्धर्वपुत्राश्च वानराः कामरूपिणः स्वै स्वै परिवृता सैन्यैर्वर्तन्ते पतिराघवः शतैः शतसहस्रैश्च वर्तन्ते कोटिभिस्तथा अयुतैश्चावृता वीर शङ्कुभिश्च परन्तप अद्भुतशतैर् मध्यैश्चान्त्यैश्च वानराः समुद्राश्च परार्धाश्च हरयो हरियूतपाः आगामिष्यन्ति ते राजन्महेन्द्रसमविक्रमाः मेघपर्वतसङ्काशा मेरुविन्द्यकृतालयाः ते त्वामभिगमिष्यन्ति राक्षसं योद्धुं माहवे निहत्य रावणं युद्धे ह्यानयिष्यन्ति मैथिलीं ततः समुद्योगम वेक्ष्य वीर्यवान् हरिप्रवीरस्य निवेश विवर्तिनः बभूव हर्षान् वसुधाधिपात्मजः प्रबुद्ध नीलोत्पल फलतुल्य दर्शनः नीलोत्पलतुल्यदर्शनः इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे अष्टात्रिंशः सर्गः।